राम राम राम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। शारदा शारदाम्बोजवदना वदनाम्बुजे, सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्, तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। असाध्य साधक स्वामिन्, असाध्यं तव किं वद। रामदूत दया सिंधो, मत्कार्यं साधय प्रभो। राम राम राम. Welcome to all of you for today's class of learning to chant Vishnu Sahasranama Stotram. Um, my sincere salutations to all the seniors, all the elders who are in this journey with us to learn to chant the Vishnu Sahasranama Stotram. In today's class, I guess in the last class, what we did was we learned the Vishnu Sahasranama till 28th shloka, if I'm not wrong. So we will revisit those shlokas now, and then we will move forward to learn the new shlokas. That's what we'll do for today. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अथ ध्यानम् शिवानी। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिगानाम् मालाक्लिप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे, कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः। अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः। चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशं नमामि। शान्ताकारं ॐ भुजगशयनं नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यम्
वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णु वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम्। चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। शिवानी। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः। ईशानी। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः। अग्राह्य शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अहः संवत्सरो व्यालः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः
वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्विधृत् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदां पतिः मरीचिर्गमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रितात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधी अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत्कुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः
here we had completed in the last class. We will move forward. Just before that, I guess there were some questions in the last class. Guess the PDF of the shlokas, the script is uploaded till 30 shlokas. So I guess there are 2 or 3 files which are uploaded. Purva Pitika with 1 file, and also the script till 30 shlokas is uploaded. So we'll upload as and when we teach in the shloka. So that is uploaded. So hopefully it should be able to, you should be able to access it. And I guess some of you had asked for repeating the shloka. So hopefully you were able to follow today when the shloka was chanted. Okay, we'll move forward. Shivani. Subhujo Durdharo Vagmi. सुभुजो दुर्धरो वाग्मी सुभुजो दुर्धरो वाग्मी Mahendro Vasudo Vasuh. महेन्द्रो वसुदो वसुः महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः. नैकरूपो बृहद्रूपः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः. शिपिविष्टः प्रकाशनः शिपिविष्टः प्रकाशनः सुभुजो भा महाप्राण. सुभुजो दुर्धरो धा again is महाप्राण. वाग्मी महेन्द्रो वसुदो वसुः. नैकरूपो बृहद्रूपः. द र and ऊकार. बृहद्रूपः दीर्घ. बृहद्रूपः. शिपिविष्टः प्रकाशनः. When we join and say it, chant Shipivishtah Prakashanah, it sounds like Takara is Mahaprana, which is not. Takara is Alpaprana. Shipivishtah Prakashanah. Ta is Alpaprana only. Subhujo Durdharo Vagmi Mahendro Vasudo Vasuhu. सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः. शिपिविष्टः प्रकाशनः. नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः. नैकरूपो बृहद्रूपः. शिपिविष्टः प्रकाशनः. सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः. ओजस्तेजोद्युतिधरः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः. प्रकाशात्मा प्रतापनः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः.
ऋद्धस्पष्टाक्षरो मन्त्रः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः चन्द्रांशुद्भास्करद्युतिः चन्द्रांशुर्भास्करद्युतिः ओजस्तेजो ओजः तेजः ओजस्तेजो सकार देर ओजस्तेजो द्युतिधरः धमः प्रण द्युति द अंड्या द्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः धमः प्रण रुद्धः स्पष्टाक्षरः again here also spashta ta is alpa prana only spashta अक्षरः स्पष्टाक्षरः मंत्रः चंद्रांशुः भास्करद्युतिः भा is महाप्राण and दीर्घ भा भास्करद्युतिः चंद्रांशुर्भास्करद्युतिः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः अमृतांशोद्भवो भानुः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः शशबिन्दुः सुरेश्वरः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः औषधं जगतः सेतुः औषधं जगतः सेतुः सत्यधर्मपराक्रमः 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 अमृतांशुद्भवो भा महाप्राण अमृतांशुद्भवो भानुः अगेन भा इज महाप्राण भानुः शशबिन्दुः सुरेश्वरः शशबिन्दुः सुरेश्वरः additional sakara comes there शशबिन्दुः सुरेश्वरः some people we tend to tell it is shashibindu sureshwarah it is not shashi shasha shashabindu sureshwarah औषधम धा महाप्राण जगतः सेतुः जगतः सेतुः जगतः सेतुः औषधं जगतः सेतुः च च जन्य औषधं जगतः सेतुः सत्य धर्म पराक्रमः ध इज महाप्राण देयर अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः
अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः औषधं जगतः सेतुः सत्यधर्मपराक्रमः औषधं जगतः सेतुः सत्यधर्मपराक्रमः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः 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 पवनः पावनो नलः पवनः पावनो नलः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामकृत्कान्तः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः भूत भव्य भवन्नाथः all three bhas are mahaprana bhuta bhavya bhavannathah tha is also mahaprana nathah pavanah pavano nalah visarga followed by pakara hence it becomes pa pavanah pavano nalah kamah kamakrit kantah kamah kamapradah प्रभुः कामप्रदः प्रभुः कामप्रदः विसर्गा प्रभुः कामप्रदः प्रभुः we should know the difference between kamaha here kamaha here it is ha dirgha vyanjana ha visarga and here it is sorry ha and dirgha and here it is visarga kamaha so we should know the difference भूतभव्यभवन्नाथः पवनः पावनो नलः भूतभव्यभवन्नाथः पवनः पावनो नलः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः भूतभव्यभवन्नाथः पवनः पावनो नलः
कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः भूतभव्यभवन्नाथः पवनः पावनोऽनलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तः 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 नैकमायो महाशनः नैकमायो महाशनः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् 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 one of the very few shlokas in Vishnu Sahasranama where you don't have a Mahaprana Akshara at all in this shloka. Yugadikrit Yugavartaha Yugadikrit Yugavartaha the Andya Yugadikrit Yugavartaha Naikamayo Mahashanaha Adrishyo Vyakta Rupascha Vyakta Ka and Ta Vyakta Rupascha Sha and Cha Rupascha सहस्रजिदनन्तजित् सहस्रजित् अनन्तजित् सहस्रजिदनन्तजित् सहस्रजिद it is not the afterwards, it is सहस्रजिदनन्तजित् na and ta सहस्रजिदनन्तजित् युगादिकृद्युगावर्तः नैकमायो महाशनः युगादिकृद्युगावर्तः नैकमायो महाशनः युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः शकारः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः
शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः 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 इष्टो विशिष्टः शिष्टेष्टः. We again, I guess we spoke about this in the last class also. The yes sign that comes here, yes, similar to yes kind of sign, English yes. We will not, we haven't covered it, so we will not talk more about it. But know that there is no difference in the pronunciation. Ishto vishishtah, as there is a slight akara that comes as ishto vishishtah, shishteshtah. Vishishtah, visarga is there, then shishteshtah. Since visarga followed by shakara, there will be additional shakara that comes. Hence, it is shishteshtah, double sha there. Ishto vishishta shishteshtah. Shikhandi, kha mahaprana, shikhandi, na and da, di, shikhandi, nahusho, vrishah, krodhaha. It is not, krodha is, the dha is mahaprana, and after that it is not visarga, it is ha, similar to in the previous sloka, vyanjana ha and dirgha. Krodhaha, krodha kritkarta, again dha is mahaprana, kritkarta. Vishwabahuhu Mahidharaha. Dha is Mahaprana. Vishwabahur Mahidharaha. Ishto Vishishta Shishteshtaha. Shikhandi Nahusho Vrishaha. इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः प्राणदो वासवानुजः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् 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 अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अच्युतः प्रथितः प्राणः.
Achyutah Pratitah, for Visarga followed by Pakara, hence it is Achyutah Prathitah. Again, Prathitah, in Prathitah, Tha is Mahaprana, and Pratitah Pranah, Pratitah Pranah. Achyutah Pratitah Pranah, Pranado Vasavanujah. Now we might ask, sir, why don't we say Pranah Pranado? Of course, we will say when we are chanting the full line together. Here, as I guess we spoke about it in one of the classes. In this, now currently we are splitting at the pada. When I say pada, 1/4 of the shloka. Achyutah Pratitah Pranah, that is 1/4. So we split there. Pranado Vasavanjah, that we call it as pada. Pada is 1/4 or 1/4, right? So we are splitting there. But if we say a full line together, Achyutah Pratitah Pranah Pranado Vasavanujah. When we chant together, it will be Pranah Pranado Vasavanujah. That's how we will chant. Okay. Second line, Apam Nidhira Dishthanam. Apam Nidhira Dishthanam. Anuswara joins with Nakara and becomes additional Nakara. Apan Nidhira, there is the two na there, and Dha is Mahaprana, Adhishthanam, Dha is Mahaprana, Tha is also Mahaprana. So there are totally 3 Mahaprana aksharas there, and one which is one double letter is there. Apan Nidhiradhishthanam, Apramattah Pratishtitah. Apramattah, there is double the tha there, Apramattah. Pratishtitah, again tha is Mahaprana. Apramattah Pratishtitah. Achyutah Pratitah Pranah Pranado Vasavanujah. Achyutah Prathitah Pranah Pranado Vasavanujah. Achyutah Prathitah Pranah Pranado Vasavanujah. Apannidhiradhishthanam Apramattah Pratishthitah. Apannidhiradhishthanam Apramattah Pratishthitah. Apannidhiradhishthanam Apramattah Pratishthitah. Achyutah Pratitah Pranah Pranado Vasavanujah. Apannidhiradhishthanam Apramattah Pratishtitah. Achyutah Prathitah Pranah Pranado Vasavanujah. Apannidhiradhishthanam Apramattah Pratishtitah. Achyutah Prathitah Pranah Pranado Vasavanujah. Apannidhiradhishthanam Apramattah Pratishtitah. Skandadharo Dhuryah. स्कन्दस्कन्दधरो धुर्यः स्कन्दस्कन्दधरो धुर्यः वरदो वायुवाहनः. वरदो वायुवाहनः वरदो वायुवाहनः वासुदेवो बृहद्भानुः. वासुदेवो बृहद्भानुः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः. आदिदेवः पुरन्दरः आदिदेवः पुरन्दरः Skandah, Skandadharah, and since Visarga followed by Sakara, it is double sab comes there. Skandadharo Dhuryah, Dha is Mahaprana. Varado
वायुवाहनः सेकेंड लाइन वासुदेवः वासुदेवो बृहद्भानुः भा इज महाप्राण वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः आदिदेवः पुरन्दरः स्कन्दधरो धुर्यः वरदो वायुवाहनः स्कन्दधरो धुर्यः वरदो वायुवाहनः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः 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 शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः अनुकूलः शतावर्तः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः अशोकः तारणस्तारः अशोकस्तारणस्तारः शूरः शौरिः जनेश्वरः शूरः शौरिर्जनेश्वरः. Here additional shakara comes and here refa comes because of the visargas that are present. शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः अनुकूलः शतावर्तः पद्मी पद्म निभेक्षणः अभास महाप्राण निभेक्षणः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः
अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः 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 पद्मगर्भः शरीरभृत् पद्मगर्भः शरीरभृत् पद्मगर्भः शरीरभृत् महर्धिर्ऋद्धो वृद्धात्मा महर्धिर्रुद्धो वृद्धात्मा महर्निर्धो महर्निर्धो वृद्धात्मा महर्धिर्ऋद्धो वृद्धात्मा महर्दिः ऋद्धः again रेफा comes there महर्धिर्ऋद्धो वृद्धात्मा महर्धिर्रुद्धो वृद्धात्मा महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः महाक्षो गरुडध्वजः महाक्षो गरुडध्वजः पद्मनाभः अरविन्दाक्षः पद्मनाभोरविन्दाक्षः भा is महाप्राण there पद्मगर्भः भा महाप्राण शरीरभृत् भा is again महाप्राण पद्मगर्भः शरीरभृत् महर्धिः ऋद्धः महर्धिर्ऋद्धः slightly confusing here mahardhi there is one refa rikara is there then rikara is then added to that is refa is rakara again mahardhir riddho that's how it needs to be chanted mahardhir riddho dha is mahaprana again riddho dha is also mahaprana mahardhir riddho वृद्धात्मा धा महाप्राण and दीर्घ वृद्धात्मा महाक्षो गरुडध्वजः ध is महाप्राण व ध्वजः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः
नैकरूपो बृहद्रूपः क्षिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः. Those were the new shlokas for today. We are exactly on time. Maybe we'll stop today. Also, we'll not be able to do practice. In the next class, we will keep it exclusively for practice sessions. So people who want to chant, we can chant. So we'll do it from first shloka, Vishwam Vishnu Vashatkaro till 38. Or maybe what we'll do is we will cover next two shlokas, 39 and 40. And from there, 1 to 40, we will do the practice session. So next session will be exclusively for practice session. Please practice well and look at the Mahaprana, Alpaprana, Dirgha, Hraswa, those kind of things. And then we can do the practice session in the next week. So I guess with that we will end the class. Maybe what we'll also do is I will see if there are any questions. Okay, so the presentation deck is updated. Okay, धन्यवादः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. Om Shanti Shanti Shantiः. Ram Ram Ram. Dhanyavadaha. Thanks for joining today. We'll meet in the next class. Ram Ram Ram.